समृतं वृषदाज्यं पशुभिस्तापुश्चित्ते वायव्यां आरण्यां ग्राम्याश्च ये तस्माज्जज्ञात् सर्वहतः ऋजसामानि जज्ञिरे कातागुंसि जज्ञिरे तस्माज्जाता अजावयः तत्पुरुषं यदधु कदिना विकल्पयन् मुखं किमस्य गौबाहु कापूरुपादावुच्येते ब्राह्मणो अस्य मुखमासीत् बाहुराजन्यकृतः ऊरु तदस्य वैश्यः पद्भ्यागुं शूद्रो अजायत चन्द्रमा मनसो जातः चक्षो सूर्यो अजायत नाभ्या आसीदन्तरिक्षम् शीष्णोऽस्यौत्समवर्ततं पद्भ्यां भूमिर्दिशिस्तोत्रात् तदा लोकागुम् अकल्पयन् वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसत्सुपारे सर्वाणि रूपाणि विचित्य धीराः नामानि कृत्वा यदास्ते धाता पुरस्ताद्यमुखाजहार चक्रप्रविद्वान् प्रतिशश्च तत्सरः तमेवं विद्वानमृतैः भवति नान्यः पन्थायनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि प्रथमान्यासन् देहनागं महिमानः सजन्ते यत्र पूर्वे स्वाध्यान्ति देवाः अभ्यन्तम्भूतः पृथिव्यै रथाच्च विश्वकर्मणः समवर्तदादि तस्य त्वष्टाविदधद्रूपमेति तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेकं पुरुषं महात्मम् आदित्यवर्णं तमसः परस्तात् तमेवं विद्वानमृतैः भवति नान्यः पन्था विद्यते जनाय प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीराः परिजानन्ति योनिम् मरीचीनां पदमिच्छस्य वेदसः यो देवेभ्य आतपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो रुचाय ब्राह्मये ब्राह्मं जनयन्तः देवा अग्रे तदब्रुवन् यस्यैवं ब्राह्मणो विद्यात् सस्य देव सन्वते ह्रीच्यते लक्ष्मीश्च वज्ञौ अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्याप्तम् इष्टं मनिषाण अमुं मनिषाण सर्वं मनिषाण ॐ तक्षं योरा वृणीमहे गातुं यज्ञाय गातुं यज्ञपतये देवी।